इन्द्रद्युङ्गपाण्ड्यघण्डाधिराज त्वल्भक्तात्मा चन्दनाद्रौ कदाचित् त्वल्सेवायामग्नधीरालुलोकेनैवागस्त्यं प्राप्तम् आतिथ्यकामम् संभृतक्रोधभार। स्तब्धात्मा त्वं भूयं भजेति शब्दाधैनं प्रत्यगात् सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम् दुग्धाम्भोधेर्मध्यभाजित्रिकूटे क्रीडन् शैले युधपोऽयं वशाभि सर्वान् जन्तूनत्यवर्तिष्टशक्त्याल्भक्तानां कुत्र नोत्कर्षलाभा स्वे न स्थेम्ना दिव्यदेशत्वशक्रिया सोऽयं खेदानप्रजानन् कदाचित् शैलप्रान्ते घर्मदान्त सरस्यां यूथै सार्धं त्वत्प्रणुन्नोभिरेमे हूहूस्तावद्देवलस्यापिशापाद हु ग्राहीभूतस्तज्जले वर्तमान जग्राहैनं हस्तिनं पाददेशे शान्त्यर्धं हि श्रान्तिदोषि स्वकानां तुल्सेवाया वैभवादुर्निरोधं युध्यन्तं तं वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै न हस्तिवर्यं व्यधास्त्वम् र्तिव्यक्तभक्ति शुण्डोत्क्षिप्तैः पुण्डरीकै समर्चन् पूर्वाभ्यस्तात्मनिष्ठम् स्तोत्रश्रेष्ठं श्रेष्ठं परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तम् ब्रह्मेशाद्यैर्नाहमित्यप्रयाते शर्वात्मा त्वं भूरिकारुण्यवेगात् तार्क्ष्यारूढ प्रेक्षितो भूपुरस्तात् हस्तीन्द्रं तं हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्यं व्यदारी गन्धर्वेऽस्मिन्मुक्तशापे सहस्तित्वल्सारूप्यं प्राप्य देदीप्यते स्म एतद्वृत्तं त्वां च मां च प्रगेयोगायेत्सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वा तेन सार्धं गतस्वं विष्णो पाहि वाताल पाहि वाताल